श्रीगुरुभ्यो नमः। अथ एकोनचत्वारिंशः सर्गः। मणिं दत्त्वा ततः सीता हनूमन्तमथाब्रवीत् अभिज्ञानमभिज्ञातम् एतद्रामस्य तत्त्वतः। मणिं दृष्ट्वा तु रामो वै त्रयाणां संस्मरिष्यति। वीरो जनन्या मम च राज्ञो दशरथस्य च। सभोजस्त्वं तमुत्साह चोदितो हरिसत्तम। अस्मिन् कार्यसमुत्साहे प्रचिन्तयेदुत्तरम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम। तस्य चिन्तययो यत्नो दुःखक्षयकरो भवेत्। हनूमन्यत्नमास्थाय दुःखक्षयकरो भव। स तथेति प्रतिज्ञाया मारुतिर्भीमविक्रमः। शिरसा वन्द्य वैदेहीं गमनायोपचक्रमे। ज्ञात्वा सम्प्रस्थितं देवे वानरं पवनात्मजं। बाष्पगद्गदया वाचा मैथिली वाक्यमुब्रवीत्। हनूमन् कुशलं ब्रूयाः सहितो रामलक्ष्मणौ। सुग्रीवं च सहामात्यं सर्वान् वृद्धांश्च वानरान्। ब्रूयास्त्वं वानरश्रेष्ठा कुशलं धर्मसंहितं। यथा च स महाबाहुर्मां तारयति राघवः। अस्मादुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि। जीवन्ति मां यथा रामः सम्भावयति कीर्तिमान्। तत्त्वया हनुमन्वाच्यं वाचा धर्ममवाप्नुहे। नित्यमुत्साहयुक्तस्य वाचः श्रुत्वा मयीरिताः। वर्धिष्यते दाशरथेः पौरुषं मदवाप्तये। मत्सन्देशयुता वाचस्त्वत्तः श्रुत्वैव राघवः। पराक्रमे मतिं वीरो विधिवत् संविधास्यति। सीतायास्तद्वचः श्रुत्वा हनूमान् मारुतात्मजः। शिरस्सिञ्जलिमाधाय वाक्यमुत्तरमब्रवीत्। क्षिप्रमीष्यति काकुत्स्थो हरियक्षप्रवरे व्रतः। यस्ते युधि विजित्यारेन् शोकं व्यपनयिष्यति। न हि पश्यामि मर्त्येषु नासुरेषु सुरेषु वा। यस्तस्य वमतो बाणान् स्थातुमुत्सहते कृतः। अप्यर्कमपि पर्जन्यमपि वैवस्वतं यमं। स हि सोढुं रणे शक्तस्तव हेतुर्विशेषतः। स हि सागरपर्यन्ता मुहिं साधितुमर्हति। त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनी। तस्य तद्वचनं श्रुत्वा सम्यक् सत्यं सुभाषितं। जानकी बहुमेनेतं वचनं चेदमब्रवीत्। ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः। प्रकृस्नेहान्वितं वाक्यं सौहार्दादनुमानयत्। यदि वा मन्यसे वीरावसेकाहमरिन्दमा। कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि। मम चैवाल्पभाग्याया सान्निध्यात् तव वानरा। अस्य शोकस्य महतो मुहूर्तं मोक्षणं भवेत्। ततो हि हरिशार्दूला पुनरागमनाय तु। प्राणानामपि सन्देहो मम स्यान्नात्र संशयः। तवादर्शनजः शोको भोजो मां परितापयेत्। दुःखपरामृष्टां दीपयन्निव वानरा। अयं च वीरसन्देहस्तिष्ठतीव ममाकृतः। सुमहान्सुत्सहायेषु गर्यक्षेषु हरीश्वरः। कथं नो खलु दुष्पारं तरिष्यन्ति महोदधिं। तानि हर्यक्षसैन्यानि तु वानरवरात्मजौ। त्रयाणामेव भूतानां सागरस्येखलङ्घने। शक्तिः स्याद्वैनतेयस्य तव वा मारुतस्य वा। तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे। किं पश्यते समाधानं तं हि कार्यविदाम्बरः। काममस्य त्वमेवैकः कार्यस्य परिसाधने। पर्याप्तः परवीरघ्नायशस्यस्ते फलोदयः। बलैः समग्रैर्युधिमां रावणं जित्य संयुगे विजये। स्वपुरं यायास्तत्तसदृशं भवेत्। बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः। मां नयेद्यदि काकुत्स्थस्तस्य सदृशं भवेत्। तद्यथा तस्य विक्रान्तमनुरूपं महात्मनः। भवेदाहवशूरस्य तथा त्वमुपपादय। तदर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं। निशम्य गुरुमाञ्छेषं वाक्यमुत्तरमब्रवीत्। देवि हर्यक्षसैन्यानामीश्वरः प्लवताम्बरः। सुग्रीवः सत्यसम्पन्नस्तवार्थे कृतनिश्चयः। स वानरसहस्राणां कोटिभिरभिसंहृतः। क्षिप्रमेष्यति वैदेही राक्षसानां निबर्हणः। तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः। मनःसङ्कल्पसम्पाता निदेशे करयस्थिताः। येषां नोपरिनाथस्तान्न तिर्यक्सज्जते गतिः। न च कर्मसु सेजन्ते महत्त्वमिततेजसः। असकृत्ते महोत्साहैः ससागरधराधरा। प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः। मद्विशिष्टाश्च तुल्याश्चासन्ति तत्र वनूकसः। मत्तः प्रत्यपरः कश्चिन्नास्ति सुग्रीवसन्निधौ। अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः। न हि प्रकृष्टाः प्रेष्यन्ते हीतरे जनाः। तदलं परितापेन देवि शोको व्यपैतु ते। एकोत्पातेन ते लङ्कामेष्यन्ति हरियूथपाः। मम पृष्ठगतौ तौ च चन्द्रसूर्याविवोदितौ। वत्सकाशं
संघो नृसिंहावागमिष्यतः। तो हि वीरो नरवरो सहितो रामलक्ष्मणौ आगम्य नगरीं लङ्कां सायके विधमिष्यतः। सगणं रावणं हत्वा राघवो रघुनन्दनः त्वामादाय वरारोहे सुपुरीं प्रति यास्यति। तदाश्वसि भद्रन्ते भवत्वं कालकाङ्क्षिणी न चिरात् दृश्यसे रामं प्रज्वलन्तमिवानलम्। निहते राक्षसेन्द्रे च स्वपुत्रामात्यबान्धवे त्वं समेष्यसि रामेण शशाङ्केनैव रोहिणी। क्षिप्रत्वं देवि शोकस्य पारं द्रक्ष्यसि मैथिली। रावणं चैव रामेण द्रक्ष्यसे निहतं बलात्। एवमाश्वास्य वैदेहीं हनूमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीं पुनरब्रवीत्। तमरिघ्नं कृतात्मानं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपागतम्। न कदंष्ट्रानुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान्। शैलाम्बुदनिकाशानां लङ्कामलयसानुषु निर्दतां कपिमुख्यानाम् आर्ये यूथान्यनीकषः। स तु मर्मणि घोरेण ताडितो मन्मथेषणा न शर्म लभते रामः सिंहार्जनैवद्विपः। रुदमा देवि शोकेन बाभूत्ते मनसो भयं शचीव भद्रा शक्रेण सङ्गमेष्यसि शोभने। रामाद्विशिष्टः पुण्योऽस्ते कश्चित् सौमित्रिणा समः। अग्निमारुतकल्पौ तौ भ्रातरौ तव संश्रयौ। नास्मिंश्चिरं वत्ससि देवि देशे रक्षो गणैरध्युषितेति रौद्रे। न ते चिरादागमनं प्रियस्य क्षमस्व मत्सङ्गमकालमात्रम्। इति सुन्दरकाण्डे एकोनचत्वारिंशः सर्गः। अथ चत्वारिंशः सर्गः। श्रुत्वा तु वचनं तस्य वायुसूनोर्महात्मनः उवाचात्मैदं वाक्यं सीतासुरसुतोपमा। त्वां दृष्ट्वा प्रियवक्तारं सम्प्रशस्यामि वानरा। अर्थसञ्जातसस्येवा वृष्टिं प्राप्य वसुन्धरा। यथा तं पुरुषं व्याघ्रं गात्रे शोकाभिकर्षितैः संस्पृशेयं सकामाकं तथा कुरुदयां मयि। अभिज्ञानं च रामस्य दद्याहरिगणोत्तमा क्षिप्ताभिषेकां काकस्य कोपादेकाक्षिशातनीम्। मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः त्वया प्रणष्टे तिलके तं किल स्मर्तुमर्हसि। सवीर्यवान् कथं सीतां घ्रतां समनुमन्यसे वसन्तीं रक्षसां मध्ये महेन्द्रवरुणोपमा। ईशचूडामणिर्दिव्यो मया सुपरिरक्षितः एतं दृष्ट्वा प्रहृष्यामि व्यसने त्वामिवानघ। ईश निर्यातितः श्रीमान् मया ते वारिसम्भवः अतः परं न शक्ष्यामि जीवितुं शोकलालसा। असह्यानि च दुःखानि वाचश्च हृदयच्छिदः राक्षसैः सह संवासं त्वत्कृते मर्शयाम्यहं। धारयिष्यामि मासन्तु जीवितं शत्रुसूदन। मासादूर्ध्वं न जीविष्ये त्वया हीना नृपात्मजा। घोरो राक्षसराजोऽयं दृष्टिश्च न सुखामयी त्वाञ्च श्रुत्वा विसज्जन्तं न जीवेयमपि क्षणं। वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितम् अथाब्रवीन्महातेजा हनूमान् मारुतात्मजः। त्वच्छोकविमुखो रामो देवि सत्येन देशभे। रामे शोकाभिभूते तु लक्ष्मणः परितप्यते दृष्टा कथञ्चिद्भवते न कालः परिदेवितुम्। इमं मुहूर्तं दुःखानामन्तं द्रक्ष्यसि भामिनी। तावुभो पुरुषौ व्याघ्रौ राजपुत्रावनिन्दितौ त्वद्दर्शनक्रतोत्साहौ लङ्कां भस्मीकरिष्यतः। अत्वा तु समरे रक्षो रावणं सह बान्धवैः। राघवौ त्वां विशालाक्षे स्वां पुरीं प्रतिनिष्यतः। यत्तु रामो विजानीयादभिज्ञानमनिन्दिते प्रीतिसञ्जननं भूयस्तस्य त्वं दातुमर्हसे। साब्रवीत् दत्तमेवाहो मयाभिज्ञानमुत्तमम् एतदेव हि रामस्य दृष्ट्वा यत्नेन भूषणम्। श्रद्धेयं हनुमन्वाक्यं तव वीर भविष्यति सतं मणिवरं गृह्या श्रीमान् प्लवगसत्तमः। प्रणम्य शिरसा देवीं गमनायोपचक्रमे तमुत्पादक्रतोत्साहम् अवेक्षर्यूथपं। वर्धमानं महावेगमुवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पगद्गदया गिरा। हनूमन् सिंहसङ्काशौ भ्रातरो रामलक्ष्मणौ सुग्रीवं च सहामात्यं सर्वान् ब्रूजा अनामयं। यथा च स महाबाहो मां तारयति राघवः अस्मादुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि। इदं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्त्सनं च
भ्रूजास्तु रामस्य गतः समीपं शिवश्च तेऽध्वास्तु हरिप्रवीरा स राजपुत्र्या प्रतिवेदितार्थः कपिः कृतार्थः परिहृष्टचेताः तदल्पशेषं प्रसमीक्ष्य कार्यं दिशम्भ्युदीचीं मनसा जगाम इति 40 सर्गः। अथ 41 सर्गः। स च वाग्भिः प्रशस्ताभिर्गमिष्यन् पूजितस्तया तस्माद्देशादपाक्रम्य चिन्तयामास वानरः अल्पशेषमिदं कार्यं दृष्टेमसि तीक्ष्णा त्रीनुपायानतिक्रम्य चतुर्थैः दृश्यते न सामरक्षस्सु गुणाश्च कल्पते न दानमर्थोपचितेषु युज्यते न भेदसाध्या परदर्पिता जनाः पराक्रमस्त्वेष ममेह रोचते न चास्य कार्यस्य पराक्रमाद्रते विनिश्चयः कश्चिदिहोपपद्यते हतप्रवीराश्चरणे तु राक्षसाः कथञ्चिदीयुर्यदिघाद्यमार्दवम् कार्ये कर्मणि वृत्ते यो बहून्यपि साधयेत् पूर्वकार्याविरोधेन स कार्यं कर्तुमर्हति न ह्येकः साधको हेतुः स्वल्पस्यापीह कर्मणः यो ह्यर्थं बहुधा वेद स समर्थोऽर्थसाधने इहैव तावत्कृतनिश्चयो ह्यहं व्रजेयमद्य प्लवगेश्वरालयं परात्मसम्मार्दविशेषतत्त्ववित् ततः कृतं स्यान्मम भर्तृशासनम् कथन्नु खल्वद्य भवेत् सुखागतं प्रसह्य युद्धं मम राक्षसैः सह तथैव खल्वात्मबलं च सारवत् समानयेन्माञ्चरणे दशाननः ततः समासाद्यरणे दशाननं समन्त्रिवर्गं सबलं सयायिनं हृदि स्थितं तस्य मतं बलं च सुखेन मत्वाहमितः पुनरुव्रजे इदमस्य दशंसस्यानन्दनोपममुत्तमम् परं नेत्रमनः कान्तं नाराद्रुमलतायुतम् इदं विध्वंसमिष्यामि शुष्कं वनमिवानलः अस्मिन् भग्ने ततः कोपं करिष्यति स रावणः ततो महत्साश्वमहारथद्विपं बलं समानिष्यति राक्षसाधिपः त्रिशूलकालाय सपट्टिशायुधं ततो महद्युद्धमिदं भविष्यति अहं च ते संयति चण्डविक्रमैः समेत्य रक्षोभिरभङ्गविक्रमः निहत्य तद्रावणचोदितं बलं सुखं गमिष्यामि हरीश्वरालयम् ततो मारुतवत् क्रुद्धो मारुतिर्भीमविक्रमः ऊवेगेन महता द्रुमान् क्षेप्तुमथारभत ततस्तद्धनुमान् वीरो बभुञ्जप्रमदावनं मत्तत्पिजसमाभुष्टं नाराद्रुमलतायुतं तद्वनं मथिते वृक्षे भिन्नैश्च सलिलाशयैः चूर्णितैः पर्वताग्रैश्च बभूव प्रियदर्शनं नाराशकुन्तविरुतैः प्रभिन्नसलिलाशयैः ताम्रैः किसलयैः क्लान्तैः क्लान्ताद्रुमलतायुतैः न बभौ तद्वनं तत्र दावानलहतं यथा व्याकुलावरणारेजुर्विह्वला इव तालताः लताग्रहैश्चित्रग्रहैश्च साधितैः व्यालैर्मृगैरार्तरवैश्च पक्षिभिः शिलाग्रहैरुन्मथितैस्तथा ग्रहैः प्रणष्टरूपं तदभून्महद्वनं सा विह्वला शोकलताप्रताना वनस्थले शोकलताप्रताना जाता दशास्य प्रमदावनस्य कपेर्बलाद्धिप्रमदावनस्य ततः स कृत्वा जगतीपतेर्महान् महद्व्यलेकं मनसो महात्मनः युयुत्सुरेको बहुभिर्महाबलैः श्रियाज्वलं स्तोरणमाश्रितः कपिः इति 41 सर्गः। अथ 42 सर्गः। ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूवुस्त्राससम्भ्रान्ताः सर्वे लङ्कानिवासिनः विद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणः रक्षसाञ्च निमित्तानि क्रूराणि प्रतिपेदिरे ततो गतायां निद्रायां राक्षस्यो विकृताननाः तद्वनं ददृशुर्भग्नं तञ्च वीरं महाकपिं सता दृष्ट्वा महाबाहुर्महासत्त्वो महाबलः चकार सुमहद्रूपं राक्षसेनां भयावहम् ततस्तु गिरिसङ्काशम् अतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा पप्रच्छुर्जनकात्मजां कोऽयं कस्य कुतो वायं किन्निमित्तमिहागतः कथं त्वया
सहानेन संवादः कृत इत्युत आचक्ष्वनो विशालाक्षे मा भूत्ते सुभगे भयं संवादमुसितापाङ्गे प्रजा किं कृतवानयम् अथाब्रवीत् तदा साध्वी सीता सर्वाङ्गशोभना रक्षसां कामरूपाणां विज्ञानेका गतिर्मम यूयमेवास्य जानीता यूयं यद्वा करिष्यति हिरेव ह्यः पादान् विजानाति न संशयः अहमप्यतिभीतास्मि नैव जानामि कोक्षयं वेद्मि राक्षसमेवैनं कामरूपिणमागतम् वैदेह्यावचनं श्रुत्वा राक्षस्यो विद्रुता द्रुतं स्थिताः काश्चित् गताः काश्चित् रावणाय निवेदितुम् रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भेमं रावणाय न्यवेदिषुः अशोकवनिका मध्ये राजन् भीमवपुः कपिः सीतया कृतसंवादस्तिष्ठत्यमितविक्रमः न च तं जानकी सीता हरिं हरिणलोचना अस्माभिर्बहुधा पृष्ठा निवेदयितुमिच्छति वासवस्य भवेद्दूतो दूतो वैश्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया तेनैवाद्भुतरूपेण यत्तत्तव मनोहरं नानामृगगणाकीर्णं प्रमृष्टं प्रमदावनं न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः यत्र सा जानकी देवे सतेन न विनाशितः जानकी रक्षणार्थं वा श्रमाद्वानोपलक्ष्यते अथवा कश्रमस्तस्या सैव तेनाभिरक्षिता चारुपल्लवपत्राढ्यं व्यंसेता स्वयमास्थिता प्रबद्धशिंशपावृक्षः स च तेनाभिरक्षितः तस्योग्ररूपस्योग्रं त्वं दण्डमाज्ञातुमर्हसि सीता सम्भाषिता येन वनं तेन विनाशितं मनः परिगृहीतां तां तव रक्षो गणेश्वरा कस्यैतामभिभाषेत यो न स्यात्युक्तजीवितः राक्षसेनां वचः श्रुत्वा रावणो राक्षसेश्वरः चिताग्निरिव ज्ज्वाला कोपसंवर्तिते क्षणः ततः क्रुद्धस्य नेत्राभ्यां प्रापतन्नश्रुबिन्दवः दीप्ताभ्यामिव दीपाभ्यां सार्चस्नेहबिन्दवः आत्मनः सदृशान् वीरान् किङ्करान् नाम राक्षसान् व्याधिदेशमहातेजा निग्रहार्थं हनुमतः तेषामशीतिसाहस्रं किङ्कराणां तरस्विनां निर्ययुग्भवनात् तस्मात् कूटमुद्गरपाणयः महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनूमद्ग्रहणोन्मुखाः ते कपिं तं समासाद्य तोरणस्थमवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकं ते गदाभिर्विचित्राभिः परिगैः काञ्चनाङ्गदैः आजग्मुर्वानरश्रेष्ठं शरैरादित्यसन्निभैः मुद्गरैः पट्टिशैः शूलैः प्रासातोमरपाणयः परिवार्य हनूमन्तं सासातस्थुरग्रतः हनूमानपि तेजस्वी शैवान् पर्वतसन्निभः क्षितावाविध्यलाङ्गूलं ननाद च महाध्वनिं स भूत्वा तु महाकायो हनूमान् मारुतात्मजः पुच्छमास्फोटयामासा लङ्कां शब्देन पूरयन् तस्या स्फोटितशब्देन महता चानुनादिना पेतुर्विहङ्गा गगनादुच्चैश्चेदमघोषयत् यत्यतिबलो रामो लक्ष्मणश्च महाबलः राजाजेति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिफलं भवेत् शिराभिश्च प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विशतां सर्वरक्षसां तस्य सन्नादशब्देन ते भवन् भयशङ्किताः ददृशुश्च हनूमन्तं सन्ध्यामेघमिवोन्नतं स्वामि सन्देशनिश्शङ्काः सतस्ते राक्षसाः कपिं चित्रे प्रहरणे भीमेरभिपेतुस्ततस्ततः सदैवैः परिवृतः शूरैः सर्वतः स महाबलः आससादाय सम्भेमं परिघं तोरणाश्रितम् सतं परिघमादाय जघानरजनीचरान् सपन्नगमिमादाय स्फुरन्तं विनता सुतः विचचाराम्बरे वीरः परिगृह्य च मारुतिः सूदयामास वज्रेण दैत्यानिव सहस्रदृक् सहत्वा राक्षसान् वीरः किङ्करान् मारुतात्मजः युद्धाकाङ्क्षी महावीरस्तोरणं समवस्थितः ततस्तस्मात् भयान्मुक्ताः कतिचित्तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन् स राक्षसानां निहतं महाबलं निशम्य राजा परिवृत्तलोचनः
समादिदेशा प्रतिमं पराक्रमे प्रहस्तपुत्रं समरे सुदुर्जयम् इति 42 सर्गः। अथ 43 सर्गः। ततः किङ्करान् हत्वा हनूमान् ध्यानमास्थितः वनं भग्नं मया चैत्यप्रासादो न विनाशितः तस्मात् प्रासादमध्यैवं इमं विध्वंसयाम्यहम् इति सञ्चिन्त्य हनुमान् मनसा दर्शयन् बलं चैत्यप्रासादमुत्प्लुत्य मेरुशृङ्गमिवोन्नतम् आरुरोह हरिश्रेष्ठो हनूमान् मारुतात्मजः आरुह्य गिरिसङ्काशं प्रासादं खरयूथपः बभो स सुमहातेजः प्रतिसूर्यम् इवोदितः सम्प्रथर्षतो दुर्धर्षा चैत्यप्रासादमुन्नतं हनूमान् प्रज्वलन् लक्ष्म्या पारयात्रोपमोऽभवत् स भूत्वा सुमहाकायः प्रभावान् मारुतात्मजः दृष्टमा स्फोटयामासालङ्कां शब्देन पूरयन् तस्या स्फोटितशब्देन महता श्रोत्रघातिना पेतुर्विहङ्गमास्तत्र चैत्यपालाश्च मोहिताः अस्त्रविजयतां रामो लक्ष्मणश्च महाबलः राजा चेति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिश्च प्रहरतः पादपैश्च सहस्रशः दर्शयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसाम् एवमुक्त्वा महाकायश्चैत्यस्थो हरियूथपः ननाद भीमनिर्ह्लादो रक्षसां जनयन् भयं तेन नादेन माता चैत्यपालाः शतं ययुः गृहीत्वा विविधानस्त्रान् प्रासान् खड्गान् परश्वथान् विसृजन्तो महाकाया मारुतिं पर्यवारयन् ते गदाभिर्विचित्राभिः परिगैः काञ्चनाङ्गदैः आजग्मुर्वानरश्रेष्ठं बाणैश्चादित्यसन्निभैः आवर्तैव गङ्गायास्तोजस्य विपुलो महान् परिक्षिप्य हरिश्रेष्ठं समभौ रक्षसां गणः ततो वातात्मजः क्रुद्धो भीमरूपं समास्थितः प्रासादस्य महास्तस्य स्तम्भं हेम परिष्कृतम् उत्पाटयित्वा वेगेन हनूमान् मारुतात्मजः ततस्तं भ्रामयामास शतथारं महाबलः तत्र चाग्निः समभवत् प्रासादश्चाप्यदह्यत दह्यमानं ततो दृष्ट्वा प्रासादं करयूथपः स राक्षसशतं हत्वा वज्रेणेन्द्र इवासुरान् अन्तरिक्षस्थितः श्रीमानिदं वचनमब्रवीत् मादृशानां सहस्राणि विसृष्टानि महात्मनां बलिनां वानरेन्द्राणां सुग्रीववशवर्तिनां अटन्ति वसुधां कृत्स्नां वयमन्ये च वानराः दशनागबलाः केचित् दशगुणोत्तराः केचिन्नागसहस्रस्य भूवस्तुल्यविक्रमाः सन्ति चोघबलाः केचित् सन्ति वायुबलोपमाः अप्रमेयबलाः केचित् तत्रासन् हरियूथपाः ईदृग्विधैस्तु हरिभिर्व्रतो दन्तनखायुधैः शतैः शतसहस्रैश्च कोटिभिश्चायुधैरपि आगमिष्यति सुग्रीवः सर्वेषां वो निषूदनः नेयमस्ति पुरीं लङ्का न यूयं न च रावणः यस्य पिक्ष्वाकुवीरेण बद्धं वैरं महात्मना इति 43 सर्गः। अद 44 सर्गः। सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बले जम्बुमाले महादंष्ट्रो निर्जगामधनुत्थरः रक्तमाल्याम्बरधरः सृग्वीरुचिरकुण्डलः महान् विवृत्तनयनश्चण्डः समरदुर्जयः धनुश्चक्रधनुः प्रख्यं महद्रुचिरसायकं विस्फारयाणो वेगेन वज्राशनिः समस्वनम् तस्य विस्फारघोषेण प्रदिशश्च नभश्चैव सा समपूर्यतः रथेन खरयुक्तेन तमागतमुदीक्ष्य सः हनूमान् वेगसम्पन्नो जहर्ष च ननाद च तं तोरणविटङ्कस्थं हनुमन्तं महाकपिं जम्बुमाले महातेजा विव्याधनिजितैश्वरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिना बाहोर्व्याधनाराचे दशभिस्तु कपीश्वरम् तस्य तच्चुषुवे ताम्रं शरेणाभिहतं मुखं शरदेवाम्बुजं फुल्लं विद्धं भास्कररश्मिना तस्य रक्तं रक्तेन रञ्जितं शुशुभे सुखम् तत्तस्य रक्तं रक्तेन रञ्जितं शुशुभे मुखं यथाकाशे महापद्मं सिक्तं काञ्चनबिन्दुभिः चुकोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वेति विपुलां ददर्श महतीं शिलां तरसा तां समुत्पाट्या चक्षेप
जगवद्बले तां शरै दशभिः क्रुद्धस्ताडयामास राक्षसः विपन्नं कर्म तद्दृष्ट्वा हनूमाश्चण्डविक्रमः सालं विपुलमुत्पाट्य भ्रामयामास वीर्यवान् भ्रामयन्तं कपिं दृष्ट्वा सालवृक्षं महाबलं चिक्षेप सुबहून् बाणान् जम्बुमालें महाबलः सालं चतुर्भिश्चिच्छेदा वानरं पञ्चभिर्भुजे उरस्येकेन बाणेन दशभिस्तुस्तनान्तरे सशरैः पूरिततनुः क्रोधेन महता व्रतः तमेव परिगं गृह्य भ्रामयामास वेगितः अतिवेगोऽतिवेगेन भ्रामयित्वा बलोत्कटः परिघं पातयामास जम्बुमालेर्महोरसे तस्य चैव शिरो नास्ते न बाहो जानुनेन च न धनुर्न रथो नाश्वास्तत्र दृश्यन्तने शवः सहतस्तरसा तेन जम्बुमाले महारथः पपात नियतो भूमौ चूर्णिताङ्ग इव द्रुमः जम्बुमालिं सुनिहतं किङ्करांश्च महाबलान् चुक्रोध रावणः श्रुत्वा क्रोधसंरक्तलोचनः सरोषसंवर्त्य ताम्रलोचनः प्रहस्तपुत्रे निहते महाबले अमात्यपुत्रानतिवीर्यविक्रमान् समाधिदेशाशु निशाचरेश्वरः इति चतुश्चत्वारिंशः सर्गः अथ पञ्चचत्वारिंशः सर्गः ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणः सुताः निर्जयो भवनात् तस्मात् सप्तसप्तार्चवर्चसः महद्बलपरिवारा धनुष्मन्तो महाबलाः कृतास्तास्त्रविदां श्रेष्ठा परस्परजयेषिणः हेमजालपरिक्षिप्तैर्ध्वजवद्भिः पताकिभिः तूयदस्वननिर्घोषैर्वाजयुक्तैर्महारथैः तप्तकाञ्चनचित्राणि चापान्यमितविक्रमाः विस्फारयन्तः संहृष्टास्तटिद्वन्त इवाम्बुदाः जनन्यस्तास्तस्तेषां विदित्वा किङ्करान् हतान् बभूवुः शोकसम्भ्रान्ताः समान्ध वसुरज्जनाः ते परस्परसङ्घर्षा तप्तकाञ्चनभूषणाः अभिपेदुर्हनूमन्तं तोरणस्थमवस्थितं सृजन्तो बाणवृष्टिं ते रथगर्जितनिस्वनाः प्रावृत्काल इवाम्भोदा विचेरो निरताम्बुदाः अवकीर्ण ततस्ताभिर्हनूमाञ्चलवृष्टिभिः अभवः संरताकारः शैलराडिव वृष्टिभिः सशरान् वञ्चयामास तेषामाशु चरः कपिः रथवेगांश्च वीराणां विचरन् विमलेम्बरे सतैः क्रीडन् धनुष्यद्भिर्व्योम्नि वीरः प्रकाशते धनुष्यद्भिर्यथा मेघैर्मारुतः प्रभुरम्बरे सकृत्वा निनतं घोरं त्रासयंस्त्वां महाचमूं चकार हनुमान् वेगं तेषु रक्षस्सु वीर्यवान् तलेनाविगतान् कांश्चित् पादैः कांश्चित् परन्तपः मुष्टिभिश्चाहनत् कांश्चिन्नखैः कांश्चित् व्यदारयत् प्रममाथोरसा कांश्चिदूरुभ्यामपरानपे केचित्तस्यैव नादेन तत्रैव पतिता भुवि ततस्तेष्वपन्नेषु भूमौ निपतितेषु च तत्सैन्यमगमत्सर्वं दिशो दश भयार्दितं विनेदुर्विस्वरं नागा निपेतुर्भुवि वाजिनः भग्ननीडध्वजच्छत्रैर्भूश्च कीर्णाभवद्रथैः स्रवतारुधिरेणाथा स्रवन्त्यो दर्शिताः पथि विविधैश्च स्वनैर्लङ्काननादविकृतं तदा सतान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्डपराक्रमः कपिः युयुत्सुरन्यैः पुनरेव राक्षसैस्तदेव वीरोऽभिजगामतोरणम् इत्यार्षे श्रीमद्रामायणे वाल्मीकियादिकाव्ये सुन्दरकाण्डे पञ्चचत्वारिंशः सर्गः श्रीसीतालक्ष्मणभरतशत्रुघ्नहनूमत्समेत श्रीरामचन्द्रप्रभोः पादारविन्दार्पणमस्तु। ॐ स्वस्ति।